अथ त्रयोदशोत्तरशततमः ततः शिरसि कृत्वा तु पादुके भरतस्तथा आरुरोकरथं कृष्णक्षत्रुघ्नेन समन्वितः वसिष्ठो वामदेवश्च चाबालिश्च दृढव्रतः अग्रतः प्रययुक् सर्वे मन्त्रिणो मन्त्रपूजिताः मन्दाकिनीं नदीं रम्यां प्राग्मुखास्ते ययुस्तथा प्रदक्षिणं च कुर्वाणाश्चित्रकूटं महागिरिं पश्यन्ता तु सहस्राणि रम्याणि विविधानि च प्रययौ तस्य पार्श्वे न ससंयो भरतस्तथा आदूराश्चित्रकूटस्य ददर्श भरतस्तदा आश्रमं यत्र स मुनिर्भरद्वाज कृतालयः सतमाश्रममागम्य भरद्वाजस्य बुद्धिमान् अवतीर्य रथात् पादौ ववन्ति भरतस्तथा ततो कृष्टो भरद्वाजो भरतं वाक्यमब्रवीत् अपि कृत्यं कृतं तात रामेण च समागतम् एवमुक्तः स तु ततो भरद्वाजेन धीमता प्रत्युवाच भरद्वाजं परतो भातृवश्च लखा स याच्यमानो गुरुणा मया च दृढविक्रमः राघवः परमप्रीतो वसिष्ठं वाक्यमब्रवीतु पितुः प्रतिज्ञां तामेव पालयिष्यामि तत्त्वतः चतुर्दशकि वर्षाणि या प्रतिज्ञा पितुर्मम एवमुक्तो महाप्राज्ञो वसिष्ठः प्रत्युवाचः वाक्यज्ञो वाक्यकुशलं राघवं वचनं महतो एति प्रयश्च संहृष्टः पादुके हेमभूषिते अयोध्यायां महाप्राज्ञयो गक्षेमकरे तव एवमुक्तो वसिष्ठेन राघवः प्राग्मुखस्थितः पादुके अधिरुह्यैते मम राजाय वै ददौ निवृत्तोऽहमनुज्ञातो रामेण सुमहात्मना अयोध्यामेव गच्छामि गृहीत्वा पादुके शुभे एतच्छ्रुत्वा शुभं वाक्यं भरतस्य महात्मनः भरद्वाचक् सुभतरं मुनिर्वाक्यमुवाचः नैतच्चित्रं नरव्याघ्रशीलवृत्तवतां वरा यदार्यं त्वयि तिष्ठेत्तु निम्नि स्पृष्टमिवोदकम् अमृतस्स महाबाहुः पिता दशरथस्तव यस्य त्वमीदृशक् पुत्रो धर्मज्ञो धर्मवश्चलक तं ऋषिं तु महात्मानमुक्तवाक्यं कृताञ्जलिः आमन्त्रयितुमारीभि चरणाभुपगृह्य च ततः प्रदक्षिणं कृत्वा भरद्वाजं पुनः पुनः भरतस्तु ययौ श्रीमानयोध्यां सह मन्त्रिभिः यानैश्च शकटैश्चैव हयै नागैश्च सा च मुहुः पुनर्निवृत्ता विस्तीर्णा भरतस्यानुयायिनी ततस्ते यमुनां दिव्यां नदीं तीर्थोर्मिमालिनीं दतृसुस्तां पुनः सर्वे गङ्गां सुभजलां नदीं तां रम्यजलसम्पूर्णां संतीर्य सह बान्धवः शृङ्गिवीरपुरं रम्यं प्रविवेश ससैनिकः शृङ्गिवीरपुराद्भूयास्त्वयोध्यां संदददर्शः अयोध्यां च ततो दृष्ट्वा पित्रा भ्रात्रा विवर्जितां भरतो दुःखसन्तप्तः सारथिं चेदमब्रवीतु सारथि पश्य विध्वस्ता सायोध्या न प्रकाशते निराकारा निरानन्दादीना प्रतिहतस्त्वरा इत्यार्षे श्रीमद् रामायणे आदिकाव्ये अयोध्याकाण्डे त्रयोदशोत्तरशततमः सर्गः।